घोरा पापकाशिनी तयानस्तन्वाशन्तमया गिरिशन्ताभिचाक्षीयामि शुङ्गिरिशन्तस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहि गुंसि पुरुषं जगत शिवेन वचसा त्वगिरिशा चावदामसि यथा न सर्वमि जगदयक्ष्मभुवसुमना सत अद्यवोचदधिवक्ता प्रथमा देव्यो विषकैश्च सर्वा चम्बयन सर्वाशयातु धान्यो अधराजी परासु असोयस्ताम्रो अरुण उतबब्रो सुमंगलाये चेन्गुरुद्राभित चिदिक्षु श्रिता सहस्रशो वेशाबुहेडी मया सोयो सर्पते नीलग्रीवो विलोहित उतेनं गोपात्रशन स्रद्रश्नुतहार्या सत्रष्टो मुनिप्लुडियातिन नमो सुनीलग्रीवाय सहस्राक्षाय मिडुसेयतो यस्य सद्मानो अम्देभ्यो करं नमः प्रमुच धन्वन समृभ्यो रात्रियो श्याम याशते हस्ते कवपरात भगभोगपविजयं धनुकपरदिनो विशल्य बाणवाहुतन्यशन शयाय कवा पुरुष निषङ्गदी या ते हेतिर्मिडुषमस्ते बभुवते धनुतयास्मान् विशतस्मक्षमया परिभुज परिते धन्वनो हेतिरस्मावृत्तु विश्वतः अथो यैधुस्तिवासरे अस्मिन् देहि तमवदत्य धनुष्टभुं सहस्राक्षशतेषु ते निशीर्य शल्यानामुखाशिवो न सुमना भवन नमस्तायुधायान तथाय दृष्णवे उभाभ्यामुते नमो भाव्यां तव धन्वने मानो महान्तमुतमानर्दकं मानोक्षतमुतमानक्षितं मानवदिविधर्मोन्मातर मान प्रियास्तनवो रुद्ररिरिकः मानस्तो केतन ये मानायुषि मानो गोषु मानो अश्वेश्वरिरिको मानो विरान् रुद्रभामिनो वधिर विस्मन्त सतमित्वा हवामहे नमो हिरण्य बाहवे सेनानी दिशां जपतिये नमो नमो वृक्षभ्यो ऋकेशभ्यो पशुनांपतिये नमो नमो शाश्विजराज विशुपते मतिनांपतिये नमो नमो हरिकेशाय भूमिदिने पुष्णांपतिये नमो नमो बबुलुषाय व्याधिने नांपतिये नमो नमो भवशेते जगतांपतिये नमो नमो रुद्राय ताय नक्षत्रनांपतिये नमो नमः सूताय हन्त्ये वनानांपतिये नमो नमो रोहिताय स्तपते वृक्षणांपतिये नमो नमो भुवन्त्ये वारे वस्कृता औषधिनियांपतिये नमो नमो मंत्रिणे वाणिज्य लक्षणांपतिये नमो नमो उच्च प्रशाक्रन्यते पतिनांपतिये नमो नमः कृष्णाय ध्यावते सतनांपतिये नमो नमः सहमानाय निव्याधिनाव्याधिनांपतिये नमो नमो निशिंगने ककुबाय सेनानांपतिये नमो नमो निचेर्वे परिचर अरणेनांपतिये नमो नमो पंचते परिवंचने स्नायुधांपतिये नमो नमः निशिंगिणाय शुद्धिमते तस्कणांपतिये नमो नमः श्रुताय विजिंगामुख समदभ्योषणतांपतिये नमो नमो नासिमदभ्योनन्तचरदभ्यो विकृतानांपतिये नमो नमो शंशनगिरिचराय कुलुचानांपतिये नमो नमो ईशमदभ्यो धन्वाभ्यो नमो नमः आतनानेभ्यो प्रतिदानेभ्यो नमः आयचन्दभ्यो शतभ्यो नमो नमः विष्णुशतभ्यो विद्याभ्यो नमो नमः स्वपदभ्यो जाग्रतभ्यो नमो नमः शयानेभ्यो आशिनेभ्यो नमो नमः शिष्टभ्यो धावभ्यो नमः नमः सभाभ्यो सभापतिभ्यो नमो नमः नमः श्वेभ्यो शपतिभ्यो नमो नमः आव्याधिनेभ्यो विद्यन्तिभ्यो नमो नमः उग्रयाभ्यो गतिभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः व्रातिभ्यो व्रातपतिभ्यो नमो नमः वृक्षभ्यो बृहस्पतिभ्यो नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यो सेनानिभ्यो नमो नमः रथिभ्यो रथभ्यो नमो नमः शत्रुभ्यो संकृतिभ्यो नमो नमः महदभ्यो अर्वद्भ्यो नमो नमः सक्षभ्यो वदकारेभ्यो नमो नमः कुलारेभ्यो कर्मारेभ्यो नमो नमः निषादेभ्यो कुंजिष्टेभ्यो नमो नमः स्वनिभ्यो मृगिभ्यो नमो नमः स्वभ्यो स्वपतिभ्यो नमो नमः भवाय च वृताय च नमः शर्वाय च पशुपतिये च नमः नीलग्रीवाय च सिद्धिगण्डाय च नमः कपर्दिने च वित्तकेशाय च नमः सहस्राक्षाय च शब्दन्वने च नमः गिरिशयाय च सिद्धिविष्टाय च नमः मृगुष्टमाय च शुमते च नमो रस्वाय च वामनाय च नमः बृहते च वर्ष्यसे च नमः वृद्धाय च समृद्धे नमः उग्राय च प्रथमाय च नमः अश्वे च अजराय च नमः शीघ्राय च सिद्ध्याय च नमः रूप्याय च अवसन्याय च नमः नादेयाय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमः मध्यमाय च अपकल्पाय च नमः जगन्याय च बुद्धन्याय च नमः सौभ्याय च प्रतिसर्याय च नमः याम्याय च क्षम्याय च नमः श्लोक्याय च अवसन्याय च नमः उर्वर्याय च खल्याय च नमः मन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः शोषणाय च असुरदाय च नमः सूराय च वेदिने च नमो बिल्विने च कचिने च नमो वर्विणे च वरुथिने च नमः श्रुताय च सप्तसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृष्णवे च ब्रह्मऋषाय च नमो निशिंगने च शुद्धिमते नमः शिक्षेषणे च आयुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वसंताय च नमः कुप्याय च वट्याय च नमो विग्रहाय च चातप्याय च नमो विद्याय च विद्युत्याय च नमो वर्ष्याय चावर्ष्याय च नमः वात्याय च रेश्माय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शंभवे च पशुपतिये च नमो उग्राय च भीमाय च नमो प्रवधाय च दुर्वधाय च नमो इंद्रे च नियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय
नमः शंभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवचराय च नमः भार्याय च आभार्याय च नमः प्रतरणाय च उत्तरणाय च नमः सिद्ध्याय च प्रियाय च नमः शस्त्राय च प्रेण्याय च नमः सिकत्याय च प्रवाह्याय च नमः किंशिलाय च क्षणियाय च नमः कपरिदिने च पुलस्ये च नमः इरिण्याय च प्रपत्याय च नमः व्रज्याय च गोष्ठाय च नमः सल्प्याय च गेह्याय च नमः हृदयाय च निवेश्याय च नमः काट्याय च गवरिष्ठाय च नमः शुष्क्याय च नित्याय च नमः पापसव्याय च रजस्याय च नमः लोप्याय च लोप्याय च नमः उर्व्याय च सूर्याय च नमः परणाय च प्रणशदाय च नमः गुर्माणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः ईशुकृतभ्यो धनसुकृतभ्यो नमो नमः विकिरीकेभ्यो देवानां हृदयेभ्यो नमः विचिन्वत्केभ्यो नमः विक्षिणित्केभ्यो नमः निर्हतेभ्यः द्रापे अंगसस्पद दरिद्र निर्लोहित आसाम प्रजानामेषां भोजनां मा भैरानो मोचन किंचनां ममधिमा रुद्राय तमसे कपर्दिने क्षद्विराय च प्रभरामय मतिः यदा शम सद्विपदे चतुष्पदे विषमृतं प्राणेऽस्मिन् नातरं यात रुद्र शिवा तनु शिवा विश्वा भेषजी शिवा रुद्र शमेशि दयानो मृड जीवसे परिणो रुद्रस्य हेतिरुणतु परितेवशस्य दुर्मतिरगायो वसिरा मदवदभ्यसु विश्वमिडवस्तकायतन्याय मृड मीडुष्टानु शिवतम शिवना सुमना भव कर में वृक्षाय दम निदाय प्रतिमसाना फिर पिनाकम विप्रदा गई विकिरेंद्र विलोहित नमस्ते भगवो यासे सहस्र कुंगेदियोस्मिन् देवा वपन्तु ताः सहस्राणि सहस्रशोभावस्तवेते ताशामि सानो भगवपराचिना मुखकृत्य संख्याता सहस्राणि ये रुद्रादि भूम्यां तेषां सहस्रयोजनो धन्वनि तन्मसि अस्मिन् महत्रणवे अंतरिक्षे भवादि तेषां सहस्रयोजनो धन्वनि तन्मसि निग्रीवाशिति कंठा दिवा रुद्रा उपस्थिता तेषां सहस्रयोजनो धन्वनि तन्मसि निग्रीवाशिति कंठा शर्वाक्षमचर तेषां सहस्रयोजनो धन्वनि तन्मसि वृक्षेषु सांस्मिचरा निग्रीवा विलोहिताः तेषागुं सहस्रयोजनो धन्वनि तन्मसि भूतानामधिपति विशिखासक परिदिनत तेषागुं सहस्रयोजनो धन्वनि तन्मसि पदां पति रक्षय एलवृदाय वृद्ध तेषागुं सहस्रयोजनो धन्वनि तन्मसि तीर्थानि प्रचलन्ति शुकासं शिग्न तेषागुं सहस्रयोजनो धन्वनि तन्मसि ये अन्येषु विद्यन्ते पात्रस्य विपतो जना तेषागुं सहस्रयोजनो धन्वनि तन्मसि ये एतावन्तस्य प्रयासस्य दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजनो धन्वनि तन्मसि नमो सुपुत्रेभ्यो ये देवी येषां वशमिषवतेभ्यो दश प्राचीर दश दक्षिणा दश प्रचिति दश दिशि दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो बन्तु ते नो मृडयन्तु ते दिश्मो यस्य तद्वेषितमशां जम्बेतत्मा नमो सुपुत्रेभ्यो ये अंतरिक्षे येषां वाति खवतेभ्यो दश प्राचीर दश दक्षिणा दश प्रचिति दश दिशि दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो बन्तु ते नो मृडयन्तु ते दिश्मो यस्य तद्वेषितमशां जम्बेतत्मा नमो सुरुद्रेभ्यो ये पृथिव्यां येषामन्ये विकमतेभ्यो दश प्राचीर दश दक्षिणा दश प्रचिति दशोर्दिशि दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते यं देशो यस्य नुद्वेष्टितमशां जम्बे दद्मः महारुद्राय नमः ओम नमस्ते रुद्रमनेव उतो इखवे नमः बाहुभ्यामुत ते नमः याते रुद्र शिवा तनुर्घोरा प्रकाशिनी दयानस्तन्वा शन्तमया गिरिशन्ताभि चाक्षयामि शृङ्गिरिशन्तस्ते विव्रस्तवे शिवां गिरित्रतां कुरुमायिगं श्रीपुरुषं जल शिवेन वचसा गिरिशाशावदामसि यथा न सर्वं जगदक्ष्माय सुमनासत अद्यवोच दधिवक्ता प्रथमो दिव्यो भिषकैः स सर्वजमेन सर्वान् यातु धान्योदराचि परासुव सोयस्ताम्ररुण उत्तमपुरुष सुमङ्गलः ये चैनं रुद्रापितो दिशो श्रिता सहस्र योजने सहस्रो विशो एडी माया सोयो सर्पद निग्रियो विलोहित उतनं गोपाद्रशन द्रष्ण दुहार्य सदृष्ट मृड्याति नः नमो सुनीलग्रीवाय सहस्राक्षाय मृडुसे यथोयश सत्वनवं तेभ्यो करं नमो ब्रह्मच धन्वनस्तुभ्यो रात्र्यो श्यामयास्यते अस्ति कवपराता भगवो वपन् विजयं धनु कपर्दिनो विशल्यो बाणवो उत्तन्नेशनस्याय कवापुरश निशंगति याते तिर्मिरुष्टमस्ते बभूवते धनु तयास्मान् विशतस्मं क्षमया परिभुज परिते धन्वनो यतिरस्मा वक्तु विश्वतो यथो यै श्रुतिस्वारेऽस्मिन् देयितम अवतत्य धनुष्टवं सहस्राक्षसतेषु निशिर्यं शल्याना मुखाशिवना सुमना भव
नमस्तायुधाय अन्नतताय दुष्णवेभाभ्याम उदिते नमो भाभ्याम तद्धन्वने मानव महान्तम उत्तमान अर्भकम मानव क्षतम मानव क्षितम मानवदि पितरमोद मातरम मानव प्रियासन रुद्र ऋषा मानस्तो केतनीय मान आयुषि मानव वशु मानव अश्वरिषु ऋषा मानव वीरान रुद्र भामिनो वधिरा विस्मंता सदमित्वा हवामहे नमो हिरण्य भावे सेनानिधि संजपति नमो नमो वृक्षभ्यो हरिकेशभ्यो पशुनामपति नमो नमो शास्त्रीजराय श्रीमते नामपति नमो नमो हरिकेशाय भूमितन पशुनामपति नमो नमो बबुलशाय व्याधिने नामपति नमो नमो भुवनश्रेते जगदामपति नमो नमो रुद्राय नक्षत्र नामपति नमो नमः सुताय हन्ति वन नामपति नमो नमो वैदय सपति वृषणामपति नमो नमो वैद्यवारे वस्कृताौषधि नामपति नमो नमो मंत्रिणवाणि जलक्षणामपति नमो नमः ऊंचेर घोषाय प्रत्यधिपति नामपति नमो नमो कृष्ण यादय ध्यावते सतनामपति नमो नमो सहस्रमानाय निव्याधि नाव्याधि नामपति नमो नमो निरेकुवास्य नामपति नमो नमो निचेर परिचरणे नामपति नमो नमो वचन्ते परिवचने स्नायुत नामपति नमो नमो निशिगना शुद्धि मते दस्त्र नामपति नमो नमः श्रुकाय गजिका सदव्योषण नामपति नमो नमो सिमदव्यो नक्त चरदव्यो गुरु विकृता नामपति नमो नमो शंशन गिरिचराय कुलचा नामपति नमो नमो शुमदव्यो दनाय केशव नमः नमो आत्मनाने प्रतितराने बेशो नमः शतभ्यो शतभ्यो नमो नमः सुशतभ्यो विधिभ्यो नमो नमः स्वपदभ्यो जागृतिभ्यो नमो नमः शयाने व्यासने बेशो नमो नमः शिष्टभ्यो धातभ्यो नमो नमः सभाभ्यो सभापतिभ्यो नमो नमः अश्वभ्यो अश्वपतिभ्यो नमो नमः आव्याधिभ्यो विद्यान्तिभ्यो नमो नमः उग्राभ्यो श्रीगुणातिभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः भ्रातृभ्यो भ्रातृपतिभ्यो नमो नमः पुरुषभ्यो पुरुषपतिभ्यो नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमः नमः सेनाभ्यो सेनानिभ्यो नमो नमः रतिभ्यो रतिभ्यो नमो नमः शत्रुभ्यो संहृतिभ्यो नमो नमः महादिभ्यो अर्भकेभ्यो अर्भकेभ्यो नमः नमः सक्षभ्यो रतकारेभ्यो नमो नमः क्लालेभ्यो कर्मारेभ्यो नमो नमः शादेभ्यो पुंजिष्टेभ्यो नमो नमः मुक्ष्वानेभ्यो मृगेभ्यो नमः नमः स्वभ्यो स्वपतिभ्यो नमो नमः भवाय च रुद्राय च शर्वाय च पशुपतये च नमः नीलवाय च श्रीकंठाय च नमः कपिलतिने च वित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः दिशयाय च श्रीभूमिष्ठाय च नमः मच्युष्माय च श्रीधीमते च नमः रसवाय च वामनाय च नमः व्रते च वश्यसे च नमः बुद्धाय च संबुद्धे नमः उग्राय प्रथमाय च नमः शिवे च जिराय च नमः शीघ्राय च सिद्धाय च नमः उदयाय च चावसन्याय च नमः नादयाय च दिव्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमः मध्यमाय च अपकलभाय च जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिश्रियाय च नमः याम्याय च क्षम्याय च नमः श्लोक्याय च आवसन्याय च नमः उर्व्याय च खल्याय च नमः वन्याय च कक्षाय च श्रवाय च प्रतिश्रवाय च नमः सुसेनाय च सुरताय च नमः सुराय च वेदिने च नमः बिल्विने कुचक वचिने च नमः वरुणे च वरुतने च नमः श्रुताय च सुरसेनाय च दुर्भ्याय च हन्याय च नमो दृष्णवे च प्रवृषाय च नमो निशिंगने च शुद्धमते नमः शिक्षेषणे च आयुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमः नादयाय च वसंताय च नमः कुप्याय च वड्याय च नमः विद्राय च चाप माता छेटा रही है नमः कुप्याय च वड्याय च नमः विद्राय च तप्याय च नमः मेध्याय च विद्याय च नमः वर्षाय च नमः वात्याय च रेशमाय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शंभवे च पशुपतिये च नमः उग्राय च भीमाय च नमः उग्रवधाय च दुर्वधाय च नमः उग्रे च नियसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शंभवाय च मयो भवाय च नमः शंकराय च मेस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च अमर्याय च प्रतरणाय च तरणाय च नमः सिद्ध्याय च कुल्याय च नमः शुद्धाय फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः केकुंशलाय क्षणियाय च नमः कप्रदिने च पूर्णस्य च मिरिण्याय च प्रपथ्याय च नमः वज्राय च गोष्ठाय च नमः सल्प्याय च गेयाय च नमो रदियाय च निवेशयाय च नमः काट्याय च गवनिष्ठाय च नमः शुष्क्याय च नित्याय च नमः पापुंसव्याय च रजस्याय च नमः लोप्याय च लप्याय च नमः उर्व्याय च सुर्व्याय च नमः परणाय च परषदाय च नमः उद्गुरुमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः सुकृतभ्यो धनस्कृतभ्यो च नमो नमः विकिरीकेभ्यो देवानागो रतियेभ्यो नमो विचिनुत्केभ्यो नमो विक्षिणुत्केभ्यो नमो अनिर्हतेभ्यो द्राव्ये अन्धसस्पतरिद्र निलोहिता संप्रचनमेषं पशुनामा भेरो मारो माचन किंच नामवती मारुद्राय दसे कपरतिने क्षैधिराय च प्रभरा महेपति
यथा समषद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामेऽस्मिन् नातरं याते रुद्र शिवा तनु शिवा विश्वभेषि शिवा रुद्रशभेषि तयानमूढ जीवसे परिणो रुद्रशेति पुनक्तु परिद्वेषस्य दुर्मतिरगायो वस्तिरामदेवदभ्यस्तु न स्वमिडमस्तो कायतनीयं मृडमिडुष्टं शिवतं शिवो न सुमना भव परमे वृक्षायुषं निधाय प्रतिवसानाचर विनाकं विवृता कविकिरेन्द्र विलोहित नमस्ते सुभगवयास्ते सहस्रपुंगेतियोऽस्मिन् वपन्तु सहस्राणि सहस्रशो भावस्तवेते यथाशामिशान भगव परिचाल्य मुखाकृत्य संख्याता सहस्राणि विरुद्रादि भूम्यां तेषां सहस्रेषु धन्वनि तन्मसे अस्मिन् मधुरे अन्तरिक्षे भवाति तेषां सहस्रेषु धन्वनि तन्मसे नीतिवाशीति कण्ठा दीवार रुद्राव पश्युता तेषां सहस्रेषु धन्वनि तन्मसे नीतिवाशीति कण्ठा सर्वक्षमाचरा तेषां सहस्रेषु धन्वनि तन्मसि ये वृक्षेषु शांस्मिशरा नीतिविलोहिता तेषां सहस्रेषु धन्वनि तन्मसि ये भूतानामधिपतियो शिखांसकप्रतिदिन तेषां सहस्रेषु धन्वनि तन्मसि ये पथां पथिरक्षये लभृताय तेषां सहस्रेषु धन्वनि तन्मसि ये तीर्थानि प्रचलन्ति सुखासनिशिङ्गन तेषां सहस्रेषु धन्वनि तन्मसि ये अन्येषु विविध्यन्ति पात्रेषु विविधजनान् तेषां सहस्रेषु धन्वनि तन्मसि एतावन्तस्य भुजासस्य दिशो रुद्रावितस्थिते तेषां सहस्रेषु धन्वनि तन्मसि नमो सुरुद्रेभ्यो देवी येषा वर्षमिषवे तेभ्यो दश प्राची दश दक्षिणा दश प्रचिति दश दिशो दश ऊर्ध्वा तेभ्यो नमोऽस्तु ते नवन्ति ते नमोऽस्तु ते यदिष्मयस्य न द्वेषितमशां जम्बेदत्म नमोऽस्तु रुद्रेभ्यो अन्तरिक्षे सवाते खव तेभ्यो दश प्राची दश दक्षिणा दश प्रचिति दश दिशि दश ऊर्ध्वा तेभ्यो नमोऽस्तु ते नवन्ति ते नमोऽस्तु ते यदिष्मयस्य न द्वेषितमशां जम्बेदत्म नमस्ते रुद्रेभ्यो पृथिव्यां येषां मनमिषवे तेभ्यो दश प्राची दश दक्षिणा दश प्रचिति दश दिशि दश ऊर्ध्वा तेभ्यो नमोऽस्तु ते नवन्तु ते नमोऽस्तु ते यं दिवसमयस्य न द्वेष्टितमशां जम्बेदत्मः महारुद्राय नमः ओम नमस्ते रुद्रमणिरुतो इखवे नमः भाव्यामुत ते नमः याते रुद्र शिवा तनुरु घोरा पापकाशिनी तया नस्तनवा शंतमया गिरिशंता विचाक्षयामि शुंगिरिशंतस्ते बिभ्रस्तवे शिवां गिरित्रतां कुरुमाय गुंसी पुरुषं जगत् शिवेन विच सर्वा गिरिशाचा वदामसि यथा न सर्वमि जगदक्षमया सुमनासत अद्यवोद्धरिवक्ता प्रथमा देव्यो विषकंस सर्वा जमेन सर्वान् यातु दानवेदराजी परासुव सोयस्ताम्रवर्ण उत्तरबहुरु सुमंगले चेन कुरुद्रापितो दिशु श्रीताः सहस्रो वैशाढ्योडिमय सोयो सर्पति निग्रह विलोहितो तरंगोपाद्रशन दृष्णधार्य सदृशमुड्याति नमः नमो सुनिग्रीवाय सहस्राश मिडुसयतयस्य सत्वानों देव्यो परम नमः ब्रह्मच धन्वनसुभ्य यात्रुराजिम्यासतस्ते अपरात पराता भगवो भगविजयं तनु कप्रतिनो विशल्य बाणवावता निशनिशय शवा परशनि संगदियाते तुर्मुनु समस्ते भवते तनुतयास्मिन् स्तवमयश्मया परिभुज परिते तनुने तिर्मासमुक्त विशतो ईसु दिस्वारे अस्मिन् देहि तमवदत्य धनुष पुंसहस्राक्ष सतेषु दिनिशिर्यं शल्याना मुखाशिवनु सुम्ना भव नमस्ताय धायन तद्विष्णु भाव्यं मुत्ते नमो भाव्यं तन्वने मानव मानतम उतनोर्वक मानव क्षतम नाक्षतम मानवदीपितमत मातरम मानव प्रियास्तन रुद्र ऋषि मानस तो केतनीय मानव मानव पशु मानव शरीर मानव विराट रुद्र भामिन वज्रस्मंत सतमित्वावा मैं नमो रीणे भावेशनानं दिशां जपति नमो नमः वृक्ष विहरिकेश पशुनांपति नमो नमः शास्त्रज्ञ विषमति नांपति नमो नमः केशव पवित्र पशुनांपति नमः नमो बबलुषाय व्याधिने नमनांपति नमो नमः भवशेते चित्तांपति नमो नमः रुद्राताय निक्षरांपति नमो नमः सुतांत्यवनांपति नमो नमः रोहितास्तपति क्षणांपति नमो नमः भवन्त्यवारि वस्कृताौषधनांपति नमो नमः मंत्रिणवाणि जगक्षणांपति नमो नमः उच्च घोषाकरण्यपति नांपति नमो नमः कृष्णाय ध्यावते सतनांपति नमः सहमान व्याधिने व्याधिनांपति नमो नमः शिंगिने ककुबास्ते नांपति नमो नमः चेरे परिचरणेंपति नमो नमः वचन्ते परिवचने संयुक्तनांपति नमो नमः शिंगिने विसुद्धमद तस्करणांपति नमो नमः श्रुकाय विजयगावं समत विष्णुतांपति नमो नमः सिमदभ्यनक्ते चरत विकृतनांपति नमो नमः शनिनगिरि चरय पुरुषनांपति नमो नमः शिमदभ्य धनाभ्यशव नमः नमः आतन्वानेभ्य प्रतिदानेभ्यशव नमः आयसन्तभ्य सतिभ्यशव नमो नमः विद्युतभ्य विद्याभ्यशव नमो नमः स्मपदभ्य जागृतिभ्यशव नमो नमः शयानेभ्य आसनेभ्यशव नमो नमः शिष्टदेभ्यो धावभ्यशव नमः सभाभ्य सभापतिभ्यशव नमो नमः अश्वभ्य अश्वपतिभ्यशव नमो नमः आव्याधिनेभ्य विद्याधिभ्यशव नमो गणाभ्य श्रभुवत्
हतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गुरुसेभ्यो बृहस्पतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनाभ्यश्च नमो नमो रथिभ्यो रथिभ्यश्च नमो नमो क्षत्रुभ्यो संहृतिभ्यश्च नमो नमो माध्यभ्यो अर्भ्यभ्यश्च नमो नमः सक्षरभ्यो रथकारेभ्यश्च नमो नमो कुलालेभ्यो कर्मारेभ्यश्च नमो नमो निषादेभ्यो पुंजिष्टेभ्यश्च नमो नमः श्वनेभ्यो मृगेभ्यश्च नमो नमः स्वभ्यो स्वपतिभ्यश्च नमो नमो भवाय च रुद्राय च सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमो कपिलतिने च विद्युकेशाय च नमो सहस्राक्षाय च शब्दमने च नमो ग्रीषयाय च सिद्धिविष्टाय च नमो मृदुष्टमाय च चेषुमते च नमो रसवाय च वामनाय च नमो बृहदेवर्षियसे च नमो वृद्धाय च सवृद्धे नमो उग्राय प्रथमाय च नमो आश्वय च अजराय च नमो शीघ्राय च सिद्ध्याय च नमो उर्म्याय च चावसन्याय च नमो नादयाय च द्वितीयाय च नमो ज्येष्ठाय च घनिष्ठाय च नमो गुरुजाय च प्रजाय च नमो मध्यमाय च अप्कल्पाय च जगन्याय च बुद्धयाय च नमो सौभ्याय च प्रतिश्रियाय च नमो याम्याय च क्षम्याय च नमो श्लोक्याय च अवसन्याय च नमो उर्व्याय च कल्याय च नमो वन्याय च दक्षाय च नमो सर्वाय च प्रतिसर्वाय च चासुर नमः आशुशेषणाय चासुरधाय च नमः सुराय च भेदिने च नमो बिल्वने च वजिने च नमो वृणे वरुथिने च नमो श्रुताय च सुरसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो दृषणवे च ब्रह्मशाय च नमो निषेणे च सुखमने च शिक्षणे च आयुधने च नमो स्वाध्याय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नित्याय च नमः कुल्याय च सरस्याय च नमो नादयाय वसन्ताय च नमो कुप्याय च वट्याय च नमो विद्राय च दातव्याय च नमो मेध्याय च विदित्याय च नमो वर्ष्याय च जावर्ष्याय च नमो वात्याय च रेशमाय च नमो वास्तव्याय च वास्तुपाय च नमो सोमाय च रुद्राय च नमो ताम्राय च अरुणाय च नमो शंभवे पशुपते च नमो उग्राय च भीमाय च नमो अग्रविधाय च त्रिविधाय च नमो अन्त्रे च नियसे च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः भार्याय च आवार्याय च नमः भद्रनाय च उत्तरनाय च नमः सीत्याय च कुल्याय च शश्व्याय च फेन्याय च नमः सिगत्याय च प्रभयाय च किंगुंशिलाय च किरण्याय च नमः कुप्रतिने च पुलसे च नमः हिरण्याय च प्रपथ्याय च नमः वृज्याय च पुष्टाय च नमः सल्प्याय च गेह्याय च नमः हृदयाय च निष्प्याय च नमः काट्याय च गदष्टाय च नमः शुष्क्याय च नित्याय च नमः पापुंसव्याय च रजस्याय च नमः लोभ्याय च लोभ्याय च नमः उर्व्याय सुर्व्याय च नमः प्रणयाय च प्रणशदाय च नमः उद्गुर्माणाय च न च विघ्नते च नमः आखिदते प्रकिदते च नमः शुक्तप्रदभ्य धनुष्प्रदभ्य च नमो नमः किरीकेभ्यो देवानां मुरद्येभ्यो नमो विचिन्वितकेभ्यो नमो विक्षिणितकेभ्यो नमः अनिर्हतेभ्यः ग्रापे अन्धसस्पदरिद्र नीलोहिताशं प्रचलम शंभुषणां भावेर्ममच्चन किञ्चिदाममति मरुद्राय दसे कपर्दिने क्षेद्विराय च प्रभरामयमतिः यदा शंसि द्विपदे चतुष्पदे विषंपुष्टं ग्रामेऽस्मिन्नातरं याते रुद्रशिवा शिवाश्वभ्यसि शिवारुद्रस्य योजितया नमुड जीवसे परिणो रुद्रशेति पुनक्तु परितिवेशेतुर्मध्ये गायवस्थिरामध्ये उद्वेशस्य समिडवस्तकायतनीयाय मृड मीडुष्टं शिवतं शिवो न सुमना भव प्रमे वृक्षाय धुम्नि धाय कृतिमसान पिनाकं विवृता कदिविकेन्द्र विलोहित नमस्ते अस्तु भगवास्य सहस्रकुंभेति अनुस्मन्ने भवन्तु ताः सहस्राणि सहस्रशो भावस्तवेते ताशामि शान भगव प्राचीना मुखकृत्य संख्याता सहस्राणि विरुद्रादि भूम्यन्तेषा पुंसः सहस्रयोजने धर्माणि तन्मसि अस्मिन् मत्रणे अन्तरिक्षे भवादितेषा सहस्रयोजने धर्माणि तन्मसि नीलग्रीवाशीति कण्ठा दिवा गोरुद्रा उपशीता देशा सहस्र रचना धन्वानि तन्मसि नीलग्रीवाशीति कण्ठा शर्वागक्षमचला देशा सहस्र रचना धन्वानि तन्मसि ये वृक्षेषु सांस्पिचरा नीलग्रीवा विलोहिता देशा सहस्र रचना धन्वानि तन्मसि भूतानामधिपति विशिखासक प्रतिदिन देशा सहस्र रचना धन्वानि तन्मसि ये पदां पति रक्षेल वृद्धाय वृद्ध देशा सहस्र रचना धन्वानि तन्मसि तीर्थानि प्रचलन्ति शुभासनि शिखर देशा गुण सहस्र रचना धन्वानि तन्मसि अन्यषु विद्यन्ति पात्र शुभदर्शना देशा सहस्र रचना धन्वानि तन्मसि ये तावन्तः भूयासस्य दिशो रुद्रावितस्त्रि तेषां सहस्र रचना धन्वानि तन्मसि नमः रुद्रेभ्यो देवी येषां वर्षमिषवतेभ्यो दश प्राचिदश दक्षिणादश प्रसिद्धि दशोर्दिश दशोर्ध्वातेभ्यो नमस्तुते नमन्तु ते नमृडन्तु ते विस्मयसन दृष्टितमशां जमिदत्म नमस्ते रुद्रेभ्यो यन्त्रिष्ये येषावातिशवतेभ्यो दश प्राचिदश दक्षिणादश प्रसिद्धि दशोर्दिश दशोर्ध्वाः तेभ्यो नमोऽन्तु ते नमृडन्तु ते विस्मयसन दृष्टितमशां जमिदत्म नमस्तु रुद्रेभ्यो पृथिव्यामेषामनमिषवतेभ्यो दश प्राचिदश दक्षिणा दश प्रतिचि दशोदिशि दशोर्ध्वातेभ्यो नमस्तु ते नमृडन्तु यस्य न द्वेष्टितमशां जमिदत्मः ओम महारुद्राय नमः। ભીખુબેન એક પાઠ તમે કરો તો હું અભિષેક કરું. હાલો તો હું કરું. બધા ઊભા થઈ ગયા.
અહીંયા કોઈને બેહવું નથી. બાપુ એક પાઠ તમે કરો ને એક પાઠમાં હું અભિષેક કરો. એક પાઠ કરો જ એક વાર. દે તો હા हरि ओम